नमस्ते सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। टाटा संघः इदं प्रथमतया भारतराष्ट्रे सेमीकण्डक्टर निर्माण वितरण मेखलायां प्रविशति स्म। इलेक्ट्रॉनिक्स मेखलायां चिप् निर्माण वितरणे स्वयं पर्याप्तार्थमेव पद्धतिः आविष्करोति। गुजरात राज्ये अहमदाबाद नगर समीपे धोळेरी देशे एव 190 कोटी रूप्यकाणि व्ययीकृत्य नूतन पद्धतिप्रदेशः आगच्छति। 2016 वर्षे डिसेम्बर् मासे चित् उत्पादनं पूर्णरूपतया करिष्यति इति टाटा संघः न्यवेदयत्। नूतनपद्धतिः भारतराष्ट्रस्य इलेक्ट्रॉनिक् मेखलायाम् अत्यन्तं प्रयोजनकरी एव भवेत्। 20,000 कर्मावसराः एतद्वारा लभन्ते च। भारतराष्ट्रे कोरोना रोगः प्रतिदिनं वर्धते इति सूचना। केरळराज्ये पूर्वेद्युः रोगस्थिरीकरणं 27 जनेषु व्याप्य आहत्य 14,000 तिष्ठन्ति। भारतेषु आगत्य 11,60,000 जनाः रोगग्रस्ताः सन्ति। मृतानां संख्याः अपि 28,000 अतिक्रामन्ति। धन्यवादः।